श्रीलक्ष्मीस्तोत्रम्। नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सततं महालक्ष्म्यै नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपिण्यै सर्वाराध्यै नमो नमः। हरिभक्तिप्रदात्री च हर्षदात्र्यै नमो नमः। कृष्णपक्षस्थितायै च कृष्णेशायै नमो नमः। चन्द्रशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठातृदेव्यै महादेव्यै नमो नमः। नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः। वैकुण्ठे या महालक्ष्मीः या लक्ष्मीः क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेः राज्यलक्ष्मीः नृपालये। गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिः सागरे जाता दक्षिणा यज्ञकामिनी। अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्धाने कव्यदाने स्वधा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा शारदा शुभा परमार्थप्रदा त्वं च हरिदास्य प्रदापरा। यया विना जगत्सर्वं भस्मीभूतमसारकम् जीवन्मृतं च विश्वं च शश्वत्सर्वं यया विना। सर्वेषां च परा माता सर्वबान्धवरूपिणी धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। यथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः। मातृहीनस्तनान्धस्तु स च जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी। अहं यावत्त्वया हीनः बन्धुहीनश्च भिक्षुकः सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै। कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितम्। प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च। इत्युक्त्वा च महेन्द्रश्च सर्वैः सुरगणैः सह प्रणमाम साश्रुनेत्रो मूर्ध्ना चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहराम् केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि। ययुर्दैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारदा। देवी ययौ हरेः क्रोडं दृष्टा क्षीरोदशायिनः। ययतुश्चैय स्वगृहं ब्रह्मेशानी च नारदा दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरोर्नरः। पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणाम्। सिद्धस्तोत्रं यदि पठेते मासमेकं च संयुतः। महासुखी च राजेन्द्रः भविष्यति न संशयः। इति श्री इन्द्रकृतमहालक्ष्मीस्तोत्रम्।